भक्तस्त्वं पर्युपासते एषाक्षरम् अव्यक्तं तेषां केवलवित्तमः श्रीभगवानुवाच मया वेश्यमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे व्रतमुपतः एकक्षरमणि तेषाम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थं ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समप्रदयः ते प्राप्नुवन्ति मामेव सर्वभूतानि ते रतः क्लेशाधिकतरस्तेषाम् अव्यक्तसक्तचेतसाम् अव्यक्ता हि गतिः देववाग्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यासमपरः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धृता मृत्युसंसारसागरं भवामि न चिरकालमया विश्वचेतसां मय्येव मन आदस्व मयि बुद्धिं निवेशय मय्येव अत उद्गम न संशयः अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मां शाप्तुं धनञ्जय अभ्यासेभ्यसमर्थोऽसि मत्परमा परमो भव अनन्येन योगेन अहमदत्मपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतेतापि शक्नोषि कर्तुं मद्योगम् आश्रितः सर्वकर्म फलत्यागं तथा कुरु यदात्मवान् श्रेयो विज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ज्ञानात् कर्म फलत्यागे त्यागः शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रीपूर्ण एव च निर्ममो निरहङ्कारः समदुःखः सुखाक्षमी सन्तुष्टः सततं योगेरात्मा दृढनिश्चयः मय्यर्पितमो बुद्धिर्यो मद्भक्तसमे प्रियः यस्मान्मद्विजते लोको लोकानुविदते च यः हर्षामर्षभयद्वेगे मुक्तो यः स च मे प्रियः अनापेक्षा शुचिर्दक्षा उदासीनो गदव्यतः सर्वारम्भपरित्यागी यो मद्भक्तसमे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभः परित्यागी भक्तिमात्री यः समे प्रियः समशत्रौ च मित्रौ च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौलिः सन्तुष्टः येन केनचित् अनिकेतः स्थिरामतिः भक्तिमान् प्रियो नरः एतु धर्मा ऋतुमिदमिदोक्तं पर्युपासते श्रद्धादानं मत्परमा भक्तस्ते अतीव मे प्रियः। हरे कृष्णा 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 हरे हरे राम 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 हरे हरे हरि बोल।